श्री धन्वंतरी स्तोत्र विशिष्ट रोगौषध बोध भावात् रोगव्रजा भाव विधान वीर न तत्रयांतश्च कदापि मोहं धन्वंतरीं वैद्यवरं नमामि। पीयूष पाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्ध सांगा गद वेद विद्यं धन्वंतरीं वैद्यवरं नमामि। स्वस्थे सुमैत्रीं करुणां रुजार्त्रे प्रीति सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षुमर्ते धन्वंतरीं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणां निजात्मजानामिव रक्षितारं धन्वंतरीं वैद्यवरं नमामि। भूतानुकंपेति परो हि धर्मः निश्चित्य पथ्येन गदग्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वंतरीं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिंगे सुशान्तौ च भवा प्रवृत्तौ चतुर्विध ज्ञान विशेष भाजं धन्वंतरीं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वंतरीं वैद्यवरं नमामि। स्पर्शावगम्येर्बहुभिस्तु भावैः शरीर जातेर गद पीडितानां आयुः प्रमाणान्यवबुध्यमानं धन्वंतरीं वैद्यवरं नमामि। असाध्यवरजं पर्याप्ययाप्यां साध्यामयान् सिद्ध सुयोग संघैः निघ्नन्तमव्याहत बुद्धिवेगं धन्वंतरीं वैद्यवरं नमामि। विशिष्ट रोगौषध बोध भावात् रोगव्रजा भाव विधान वीरं न तत्रयांतश्च कदापि मोहं धन्वंतरीं वैद्यवरं नमामि। पीयूष पाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्ध सांगा गद वेद विद्यं धन्वंतरीं वैद्यवरं नमामि। स्वस्थे सुमैत्रीं करुणां रुजार्त्रे प्रीति सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षुमर्ते धन्वंतरीं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणां निजात्मजानामिव रक्षितारं धन्वंतरीं वैद्यवरं नमामि। भूतानुकंपेति परो हि धर्मः निश्चित्य पथ्येन गदग्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वंतरीं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिंगे सुशान्तौ च भवा प्रवृत्तौ चतुर्विध ज्ञान विशेष भाजं धन्वंतरीं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वंतरीं वैद्यवरं नमामि। स्पर्शावगम्येर्बहुभिस्तु भावैः शरीर जातेर्गद पीडितानां आयुः प्रमाणान्यवबुध्यमानं धन्वंतरीं वैद्यवरं नमामि। असाध्यवरजं पर्याप्ययाप्यां साध्यामयान् सिद्ध सुयोग संघैः
నిఘ్నంతమ వ్యాహత బుద్ధివేగం తన్వంతరిం వైద్యవరం నమామి. విశిష్ట రోగౌషధ బోధ భావాత్ రోగవ్రజాభావ విధాన వీరం న తత్రయాంతశ్చ కదాపి మోహం ధన్వంతరిం వైద్యవరం నమామి. పీయూష పాణిం కుశలం క్రియాసు ధీరం నిరీహం శుభదం దయాలుం ప్రబుద్ధ సాంగాగద వేద విద్యం ధన్వంతరిం వైద్యవరం నమామి. స్వస్థేషు మైత్రీం కరుణాం రుజార్త్రే ప్రీతి సుసాధ్యే విదధానమేవ ఉపేక్షణం చాసు ముముక్షుమర్తే ధనవంతరిం వైద్యవరం నమామి. ఇచ్చంతమగ్ర్యం పరమం స్వధర్మం దుఃఖాత్ ప్రయత్నేన సదాతురాణాం నిజాత్మజానామివ రక్షితారం ధనవంతరిం వైద్యవరం నమామి. భూతానుకంపేతి పరోహి ధర్మహం నిశ్చిత్యపథ్యేన గదగ్నమస్మాత్ సుసిద్ధిమంతం సుఖినం ప్రశాంతం ధనవంతరిం వైద్యవరం నమామి. పుంసాం గదానాం వివిధే నిదానే లింగేషు శాంతౌ చ భవా ప్రవృత్తౌ చతుర్విధ జ్ఞాన విశేష భాజం ధనవంతరిం వైద్యవరం నమామి. దేశస్య కాలస్య తనోర్గదానాం ద్రవ్యశ్చ దోషస్య రసస్య చాపి అశేష తత్వజ్ఞవరం ప్రభావాత్ ధన్వంతరిం వైద్యవరం నమామి. స్పర్శావగమ్యేర్బహుభిస్తు భావైః శరీరజాతైర్గదపీడితానాం ఆయుః ప్రమాణాన్యవబుధ్యమానాం ధన్వంతరిం వైద్యవరం నమామి. అసాధ్యవరజం పర్యాప్యయాప్యాన్ సాధ్యామయాన్ సిద్ధసుయోగసంఘే నిఘ్నంతమవ్యాహత బుద్ధివేగం ధన్వంతరిం వైద్యవరం నమామి. విశిష్ట రోగౌషధ బోధ భావాత్ రోగవ్రజాభావ విధాన వీరం న తత్రయాంతశ్చ కదాపి మోహం ధన్వంతరిం వైద్యవరం నమామి. పీయూష పాణిం కుశలం క్రియాసు ధీరం నిరీహం శుభదం దయాలుం ప్రబుద్ధ సాంగాగద వేద విద్యం ధన్వంతరిం వైద్యవరం నమామి. స్వస్థేషు మైత్రీం కరుణాం రుజార్త్రే ప్రీతి సుసాధ్యే విదధానమేవ ఉపేక్షణం చాసు ముముక్షుమర్తే ధనవంతరిం వైద్యవరం నమామి. ఇచ్చంతమగ్ర్యం పరమం స్వధర్మం దుఃఖాత్ ప్రయత్నేన సదాతురాణాం నిజాత్మజానామివ రక్షితారం ధనవంతరిం వైద్యవరం నమామి. భూతానుకంపేతి పరోహి ధర్మహం నిశ్చిత్యపథ్యేన గదగ్నమస్మాత్ సుసిద్ధిమంతం సుఖినం ప్రశాంతం ధనవంతరిం వైద్యవరం నమామి. పుంసాం గదానాం వివిధే నిదానే లింగేషు శాంతౌ చ భవా ప్రవృత్తౌ చతుర్విధ జ్ఞాన విశేష భాజం ధనవంతరిం వైద్యవరం నమామి. దేశస్య కాలస్య తనోర్గదానాం ద్రవ్యశ్చ దోషస్య రసస్య చాపి అశేష తత్వజ్ఞవరం ప్రభావాత్ ధన్వంతరిం వైద్యవరం నమామి. స్పర్శావగమ్యేర్బహుభిస్తు భావైః శరీరజాతైర్గదపీడితానాం ఆయుః ప్రమాణాన్యవబుధ్యమానాం ధన్వంతరిం వైద్యవరం నమామి. అసాధ్యవరజం పర్యాప్యయాప్యాన్
साध्यामयान सिद्ध सुयोग संघे निघ्नंतम व्याहत बुद्धिवेगम धन्वंतरिम वैद्यवरम नमामि। विशिष्ट रोगौषध बोध भावात् रोगव्रजा भाव विधान वीरम न तत्रयांतश्च कदापि मोहम धन्वंतरिम वैद्यवरम नमामि। पीयूष पाणिम कुशलम क्रियासु धीरम निरीहम शुभदम दयालुम प्रबुद्ध सांगा गद वेद विद्यम धन्वंतरिम वैद्यवरम नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्त्रे प्रीति सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षुमर्ते धन्वंतरिम वैद्यवरम नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणां निजात्मजानामिव रक्षितारं धन्वंतरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन गदग्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वंतरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिंगे सुशांतौ च भवा प्रवृत्तौ चतुर्विध ज्ञान विशेष भाजं धन्वंतरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वंतरिं वैद्यवरं नमामि। स्पर्शावगम्येर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानां आयुः प्रमाणान्यवबुध्यमानं धन्वंतरिं वैद्यवरं नमामि। असाध्यवरजं परियाप्ययाप्यां साध्यामयान सिद्ध सुयोग संघे निघ्नंतम व्याहत बुद्धिवेगम धन्वंतरिं वैद्यवरं नमामि। विशिष्ट रोगौषध बोध भावात् रोगव्रजा भाव विधान वीरम न तत्रयांतश्च कदापि मोहम धन्वंतरिं वैद्यवरं नमामि। पीयूष पाणिम कुशलम क्रियासु धीरम निरीहम शुभदम दयालुम प्रबुद्ध सांगा गद वेद विद्यम धन्वंतरिम वैद्यवरम नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्त्रे प्रीति सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षुमर्ते धन्वंतरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणां निजात्मजानामिव रक्षितारं धन्वंतरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन गदग्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वंतरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिंगे सुशान्तौ च भवा प्रवृत्तौ चतुर्विध ज्ञान विशेष भाजं धन्वंतरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वंतरिं वैद्यवरं नमामि। स्पर्शावगम्येर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानां आयुः प्रमाणान्यवबुध्यमानं धन्वंतरिं वैद्यवरं नमामि।
असाध्य वरजं परियाप्ययाप्यान् साध्यामयान् सिद्ध सुयोग संघे निघ्नन्तम व्याहत बुद्धि वेगं धन्वंतरिं वैद्यवरं नमामि। विशिष्ट रोगौषध बोध भावात् रोगव्रजा भाव विधान वीरं न तत्रयान्तश्च कदापि मोहं धन्वंतरिं वैद्यवरं नमामि। पीयूष पाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्ध सांगा गदवेद विद्यं धन्वंतरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्त्रे प्रीति सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षुमर्ते धन्वंतरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदातुराणां निजात्मजानामिव रक्षितारं धन्वंतरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्यपथ्येन गदग्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वंतरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिंगे सुशान्तौ च भवा प्रवृत्तौ चतुर्विधज्ञान विशेष भाजं धन्वंतरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वंतरिं वैद्यवरं नमामि। स्पर्शावगम्येर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानां आयुः प्रमाणान्यवबुध्यमानं धन्वंतरिं वैद्यवरं नमामि। असाध्यवरजं परियाप्ययाप्यान् साध्यामयान् सिद्ध सुयोग संघे निघ्नन्तम व्याहत बुद्धि वेगं धन्वंतरिं वैद्यवरं नमामि। विशिष्ट रोगौषध बोध भावात् रोगव्रजा भाव विधान वीरं न तत्रयान्तश्च कदापि मोहं धन्वंतरिं वैद्यवरं नमामि। पीयूष पाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्ध सांगा गदवेद विद्यं धन्वंतरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्त्रे प्रीति सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षुमर्ते धन्वंतरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदातुराणां निजात्मजानामिव रक्षितारं धन्वंतरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्यपथ्येन गदग्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वंतरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिंगे सुशान्तौ च भवा प्रवृत्तौ चतुर्विधज्ञान विशेष भाजं धन्वंतरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वंतरिं वैद्यवरं नमामि। स्पर्शावगम्येर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानां आयुः प्रमाणान्यवबुध्यमानं
धन्वंतरिम वेद्यवरम नमामि असाध्यवरजम परियाप्ययाप्यान साध्यामयान सिद्ध सुयोग संघे निघ्नंतम व्याहत बुद्धि वेगम धन्वंतरिम वेद्यवरम नमामि। विशिष्ट रोगौषध बोध भावात् रोगव्रजा भाव विधान वीरम न तत्रयांतश्च कदापि मोहम धन्वंतरिम वैद्यवरम नमामि। पीयूष पाणिम कुशलम क्रियासु धीरम निरीहम शुभदम दयालुम प्रबुद्ध सांगा गदवेद विद्यम धन्वंतरिम वैद्यवरम नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्त्रे प्रीति सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षुमर्ते धन्वंतरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदातुराणां निजात्मजानामिव रक्षितारं धन्वंतरिं वैद्यवरं नमामि। भूतानुकंपेति परो हि धर्मः निश्चित्यपथ्येन गदग्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वंतरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिंगे सुशान्तौ च भवा प्रवृत्तौ चतुर्विध ज्ञान विशेष भाजं धन्वंतरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वंतरिं वैद्यवरं नमामि। स्पर्शावगम्येर्बहुभिस्तु भावैः शरीर जातेर्गद पीडितानां आयुः प्रमाणान्यवबुध्यमानं धन्वंतरिं वैद्यवरं नमामि। असाध्यवरजं परियाप्ययाप्यान् साध्यामयान् सिद्ध सुयोग संघैः निघ्नंतम व्याहत बुद्धि वेगम धन्वंतरिं वैद्यवरं नमामि। विशिष्ट रोगौषध बोध भावात् रोगव्रजा भाव विधान वीरम न तत्रयांतश्च कदापि मोहम धन्वंतरिं वैद्यवरं नमामि। पीयूष पाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्ध सांगा गदवेद विद्यं धन्वंतरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्त्रे प्रीति सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षुमर्ते धन्वंतरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदातुराणां निजात्मजानामिव रक्षितारं धन्वंतरिं वैद्यवरं नमामि। भूतानुकंपेति परो हि धर्मः निश्चित्यपथ्येन गदग्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वंतरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिंगे सुशान्तौ च भवा प्रवृत्तौ चतुर्विध ज्ञान विशेष भाजं धन्वंतरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेष तत्त्वज्ञवरं प्रभावात् धन्वंतरिं वैद्यवरं नमामि। स्पर्शावगम्येर्बहुभिस्तु भावैः शरीर जातेर्गद पीडितानां
आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वेद्यवरं नमामि असाध्यवरजं परियाप्ययाप्यान् साध्यामयान् सिद्धसुयोगसङ्घे निघ्नन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वेद्यवरं नमामि विशिष्टरोगौषधबोधभावात् रोगव्रजाभावविधानवीरं न तत्रयान्तश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गागदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि स्वस्थेषु मैत्रीं करुणां रुजार्त्रे प्रीति सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षुमर्ते धन्वन्तरिं वैद्यवरं नमामि इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदातुराणां निजात्मजानामिव रक्षितारम् धन्वन्तरिं वैद्यवरं नमामि भूतानुकम्पेति परो हि धर्मः निश्चित्यपथ्येन गदग्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि पुंसां गदानां विविधे निदाने लिंगे सुशान्तौ च भवा प्रवृत्त चतुरविधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि स्पर्शावगम्येर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि असाध्यवरजं परियाप्ययाप्यान् साध्यामयान् सिद्धसुयोगसङ्घे निघ्नन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि विशिष्टरोगौषधबोधभावात् रोगव्रजाभावविधानवीरं न तत्रयान्तश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गागदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि स्वस्थेषु मैत्रीं करुणां रुजार्त्रे प्रीति सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षुमर्ते धन्वन्तरिं वैद्यवरं नमामि इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि भूतानुकम्पेति परो हि धर्मः निश्चित्यपथ्येन गदग्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि पुंसां गदानां विविधे निदाने लिंगे सुशान्तौ च भवा प्रवृत्तौ चतुरविधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि स्पर्शावगम्येर्बहुभिस्तु भावैः
शरीर जातेर गद पीडितानां आयुः प्रमाणान्यवबुध्यमानं धन्वंतरिं वेद्यवरं नमामि असाध्यवरजं परियाप्ययाप्यां साध्यामयान् सिद्ध सुयोग संघे निघ्नंतमव्याहत बुद्धिवेगं धन्वंतरिं वेद्यवरं नमामि विशिष्ट रोगौषध बोध भावात् रोगव्रजा भाव विधान वीरं न तत्रयान्तश्च कदापि मोहं धन्वंतरिं वेद्यवरं नमामि पीयूष पाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्ध सांगा गद वेद विद्यं धन्वंतरिं वेद्यवरं नमामि स्वस्थे सुमैत्रीं करुणां रुजार्त्रे प्रीति सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षुमर्ते धन्वंतरिं वैद्यवरं नमामि इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणां निजात्मजानामिव रक्षितारं धन्वंतरिं वैद्यवरं नमामि भूतानुकम्पेति परो हि धर्मः निश्चित्यपथ्येन गदग्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वंतरिं वैद्यवरं नमामि पुंसां गदानां विविधे निदाने लिंगे सुशान्तौ च भवा प्रवृत्तौ चतुर्विधज्ञान विशेषभाजं धन्वंतरिं वैद्यवरं नमामि देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वंतरिं वैद्यवरं नमामि स्पर्शावगम्येर्बहुभिस्तुभावैः शरीरजातेर्गदपीडितानां आयुः प्रमाणान्यवबुध्यमानं धन्वंतरिं वेद्यवरं नमामि असाध्यवरजं परियाप्ययाप्यां साध्यामयान् सिद्ध सुयोग संघे निघ्नंतमव्याहत बुद्धिवेगं धन्वंतरिं वेद्यवरं नमामि विशिष्ट रोगौषध बोध भावात् रोगव्रजा भाव विधान वीरं न तत्रयान्तश्च कदापि मोहं धन्वंतरिं वेद्यवरं नमामि पीयूष पाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्ध सांगा गद वेद विद्यं धन्वंतरिं वेद्यवरं नमामि स्वस्थे सुमैत्रीं करुणां रुजार्त्रे प्रीति सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षुमर्ते धन्वंतरिं वैद्यवरं नमामि इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणां निजात्मजानामिव रक्षितारं धन्वंतरिं वैद्यवरं नमामि भूतानुकम्पेति परो हि धर्मः निश्चित्यपथ्येन गदग्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वंतरिं वैद्यवरं नमामि पुंसां गदानां विविधे निदाने लिंगे सुशान्तौ च भवा प्रवृत्तौ चतुर्विधज्ञान विशेषभाजं धन्वंतरिं वैद्यवरं नमामि देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वंतरिं वैद्यवरं नमामि।
स्पर्शावगम्येर बहुभिस्तु भावे शरीर जातेर गद पीडितानां आयुः प्रमाणान्यवबुध्यमानं धन्वंतरिं वेद्यवरं नमामि असाध्यवरजं परियाप्ययाप्यान् असाध्यामयान् सिद्ध सुयोग संघे निघ्नंतमव्याहत बुद्धिवेगं धन्वंतरिं वेद्यवरं नमामि।